य इमे द्यावापृथिवी जजानयोद्रातिम् कृत्वा भुवनानि वस्ते यस्मिन् क्षियन्ति प्रतिषष्ठुर्वीर्याः पतङ्गो अनुविचाकशीति तस्य देवस्य क्रुद्धस्यैरदागो एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् यस्मात् वातारुदथा पवन्ते यस्मात् समुद्राधिविक्षरन्ति तस्य देवस्य क्रुद्धस्यैरदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् यो मारयति प्राणयति यस्मात् प्राणम् भुवनानि विश्वा तस्य देवस्य क्रुद्धस्यैरदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् यः प्राणेन द्यावाः पृथिवी कल्पयत्यपानेन समुद्रस्य जठरं यः पिबर्ति तस्य देवस्य रुद्रस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् यस्मिन् विराट् परमेष्ठी प्रजापतिरज्ञर्वैश्वानरः सह पन्त्याश्रितः यः परस्य प्राणम् परमस्य आददे तस्य देवस्य वृद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् यस्मिन् सर्वे पञ्चदिशो अधिश्रिताश्चतस्रावो यज्ञस्य त्रयोक्षराः योऽन्तरारोदसी क्रुद्धश्चक्षुरैक्षत तस्य देवस्य क्रुद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् यो अन्नादो अन्नपतिर्बभूव ब्रह्मणस्पतिरोदयः भूतो भविष्यद्भवनस्य यस्पतिस्तस्य देवस्य क्रुद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् अहोरात्रैर्विमीतम् त्रिंशदङ्गम् त्रयोदशम् मासम् यो निर्मिमीते तस्य देवस्य क्रुद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् कृष्णम् निजानम् हरयस्वपर्णा अपोवसानादिवमुत्पातन्ति ताववृत्रम् सदनादृतस्य तस्य देवस्य क्रुद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् यत्ते चन्द्रम् कश्यपरोचनावद्यसंहितम् पुष्करम् चित्रभानु यस्मिन् सूर्यार्पिताः सप्तसागम् तस्य देवस्य क्रुद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् बृहदेन मनोमस्ते पुरस्तादन्तरम् प्रतिगृह्णाति पश्चात् ज्योतिर्वसारे सदमप्रमादम् तस्य देवस्य क्रुद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् बृहदन्यतः पक्षाधीर्दन्तरमन्यतः सबले सद्धीः यद्रोहीतमजनन्ददेवास्तस्य देवस्य क्रुद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् स वरुणः सायमग्निर्भवति समित्रो भवति प्रातरुद्यम् सविता भूत्वान्तरिक्षेण याति स इन्द्रो भूत्वा तपतिमध्यतो दिवम् तस्य देवस्य क्रुद्धस्यैतदागो य एवम् विद्वांसम् ब्राह्मणम् जिनाति उद्वेपयरोहितप्रक्षीणेः ब्रह्मज्ञस्य प्रतिमुञ्च पाशान् सहस्राण्यम् विजताः। वराहस्य पक्षौ हरेर्हंसस्य पततः स्वर्गम्। स देवान् सर्वानुरस्युपदद्य सम्पश्यन् याति भुवनानि विश्वा तस्य देवस्य क्रुद्धश्रीतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। अयं स देवो अप्स्वान्तः सहस्रमोणः पुरुषाको अत्रिः। यैदं विश्वं भुवनं जजान तस्य देवस्य वृद्धस्यैतदागो एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। शुक्रं वहन्ति हरजोरघुष्टतो देवं दिविवर्चसा भ्राजमानम्। यस्योद्भादिवम् तन्वास्तवम् चर्वान् सुवर्णैः पटरैर्विभाजितस्य देवस्य वृद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। येनादित्यान् हरितः संवहन्ति येन यज्ञेन बहवो यन्ति प्रजानन्ताः। यदेकं ज्योतिर्बहुधा विभाति तस्य देवस्य वृद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। सप्तयुञ्जन्ति रथमेकचक्रमेको अश्वो वहति सप्तनामा। ऋणाभिचक्रमजरमनर्वै यत्रेमा विश्वा भुवनाभीतस्थुस्तस्य देवस्य क्रुद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। अष्टधा युक्तो वहति वह्निरुग्रः पिता देवानां जनितामतीनाम्। ऋतस्य मनसामिमानः सर्वादिशः पवते मातरिष्वातस्य देवस्य क्रुद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। सम्यञ्चन्तन्तुम् प्रतिशोधु सर्वाः अन्तर्गायत्र्यामृतस्य गर्भे तस्य देवस्य वृद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। निम्रस्तिस्रोतिस्रस्तिरजांसि दिवो अङ्गतिस्रः। विद्वादे अग्ने त्रेधा चरित्रम् त्रेधा देवानां जनिमानि विद्वतस्य देवस्य रुद्रस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। बीजौर्णोः पृथिवीम् जायमान आस पुत्रमदधादन्तरिक्षे तस्य देवस्य वृद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। त्वमग्ने क्रतुभिः केतुभिर्हीतोऽर्कसमिद्धमुदरोजसादिभिः किमभ्यार्चन् मरुतः पृश्नेवातरो यद्रोहितमजनन्तदेवास्तस्य देवस्य क्रुद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। यात्मदावरदायस्य विश्व उपासते प्रशिषं यस्य देवाः। योऽस्येषेद्युपदो यश्चतुष्पदस्तस्य देवस्य वृद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। एकपात्युपदो भूयो विचक्रमेत्रिपात्रिपादमभ्येति पश्चात् चतुष्पाच्चक्रे द्विपदामभिस्वरे सम्पश्यन् पङ्क्तिमुपतिष्ठमानस्तस्य देवस्य क्रुद्धस्यैतदागो य एवं विद्वांसं ब्राह्मणं जिनाति। उद्वेपयरोहितः प्रक्षीणेः ब्रह्मज्यस्य प्रतिमुञ्च पाशान्। कृष्णायाः पुत्रोऽर्जुनो रात्र्याः वत्सो जायत। सहद्यामधिरोहतिरोहितः सरेति सविता विवस्वद्दिवस्पृष्टेव चाकर्षत् रश्मिभिर्नभावृतम् महेन्द्रहेत्यावृतः स धाता स विधत्ता स वायुर्न भवुच्छेदम् रश्मिभिर्नभावृतम् महेन्द्रेत्यावृतः सोऽर्यमासवरुणः स रुद्रः स महादेवः रश्मिभिर्नभावृतम् महेन्द्रेत्यावृतः सो अग्निः स मुरोर्यः स वो एव महायः रश्मिभिर्नभावृतम् महेन्द्रेत्यावृतः तम् वत्सा उपतिष्ठन्त्येकशीर्षाणो युतो दश रश्मिभिर्नभावृतम् महेन्द्रेत्यावृतः पश्चात्प्राञ्चातन्वन्ति यदुदेति विभासति रश्मिभिर्नभावृतम् महेन्द्रेत्यावृतः तस्यैषमारोतो गणस्वयेति शित्यावृतः रश्मिभिर्नभावृतम् महेन्द्रेत्यावृतः तस्यैवेन कोशाः विष्टम्भानवधाहिताः स प्रजाभ्यो विपश्यति यच्च प्राणति यच्च न तमिदम् निगतम् सहस्र एष एक एकमृदेक एव एते अस्मिन् देवाय एकमृतो भवन्ति कीर्तिश्च यशश्चाम्भश्च नभश्च ब्राह्मणवर्च संचान्नम् चान्नाद्यम् च यदेतम् देवमेकमृतम् वेद न द्वितीयो न तृतीयश्चतुर्थो नाप्युच्यते यदेतम् देवमेकमृतम् वेद न पञ्चमो न षष्ठः सप्तमो नाप्युच्यते यदेतम् देवमेकमृतम् वेद नाष्टमो न नवमो दशमो नाप्युच्यते यदेतम् देवमेकमृतम् वेद स सर्वस्मै विपश्यति यच्च प्राणति यच्च न यदेतम् देवमेकमृतम् वेद तमिदम् निगतम् सहस्र एकमृदेक एव यदेतम् देवमेकमृतम् वेद सर्वे अस्मिन् देवाय एकमृतो भवन्ति यदेतम् देवमेकमृतम् वेद ब्रह्म च तमश्च कीर्तिश्च यशश्चाम्भश्च नभश्च ब्राह्मणवर्च संधान्नम् चान्नाद्यम् च यदेतम् देवमेकमृतम् वेद भूतम् च भव्यम् च श्रद्धा च रुचिश्च स्वर्गश्च स्वधा च यदेतम् देवमेकमृतम् वेद स एव मृत्युः सोऽमृतम् सोऽभ्वांसरक्षाः स रुद्रो वसुमतिर्वसुदेवे नमो भागे वषट्कारो न संहीतः तस्येमे सर्वे यातवोपप्रशिषमासते तस्यामो सर्वा नक्षत्रावशे चन्द्रमसा सह स वा अह्नो जायत तस्मादः रजायत स वै रात्र्याः अजायत तस्मात् रात्रिरजायत स वा अन्तरिक्षादजायत तस्मादन्तरिक्षमजायत स वै वायोरजायत तस्माद् वायुरजायत स वै दिवो जायत तस्माद्यौरध्यजायत स वै दिग्भ्यो जायत तस्माद्दिशो जायन्त स वै भूमेरजायत तस्माद् भूमिरजायत स वा अग्नेरजायत तस्मादग्निरजायत स वा अभ्यो जायत तस्मादापो जायन्त स वा ऋग्भ्यो जायत तस्मादो जायन्त स वै यज्ञादजायत तस्माद्यज्ञो जायत स यज्ञस्तस्य यज्ञस्य शिरस्कृतम् सस्तरविद्योदते तवो अश्मानमस्यति पापाय वा भद्राय वा पुरुषायासूराय वा यद्वा गणोशोषधेर्यद्वा वर्षसि भद्रया यद्वा जन्यमवीवृधः तावांस्ते भगवन्महिमोहो ते तन्वः शतम् उपो देवध्वे बद्धानि यदिवादिर्यद्भुतम् भूयानिन्द्रो न पुरात् भूयानिन्द्रादिमृत्युभ्यः भूयारात्याश्रत्यापतिस्त्वमिन्द्रादिविभो प्रभूरितो वयम् नमस्ते अस्तु पश्यत पश्य मा पश्यत अन्नाद्येन यशसा तेजसा ब्राह्मणवर्चसेन। सह इति त्वोपास्महे वयम्। नमस्ते अस्तु पश्यत पश्य मा पश्यत अन्नान्येन यशसा तेजसा ब्राह्मणवर्चसेन अम्भो अरुणम् रजतम् रजः सह इति त्वोपास्महे वयम्। नमस्ते अस्तु पश्यत पश्य मा पश्यत अन्नाद्येन यशसा तेजसा ब्राह्मणवर्चसेन उरुप्रसः सुभोर्भुवैः त्वोपास्महे वयम्। नमस्ते अस्तु पश्यत पश्य मा पश्यत अन्नान्येन यशसा तेजसा ब्राह्मणवर्चसेन प्रदोवरोद्यतो लोक इति त्वोपास्महे वयम्। नमस्ते अस्तु पश्यत पश्य मा पश्यत अन्नान्येन यशसा तेजसा ब्राह्मणवर्चसेन भवद्वसुरिदद्वसुः संयद्वसुरायद्वसुरिति त्वोपास्महे वयम्। नमस्ते अस्तु पश्यत पश्य मा पश्यत अन्नाद्येन यशसा तेजसा ब्राह्मणवर्चसेन। इति त्रयोदशं काण्डं समाप्तम्। अथ चतुर्दशं काण्डम्। ॐ सत्येनोत्तभिता भूमिः सूर्येणोत्तभिताद्याः ऋतेनादित्यास्तिष्ठन्ति दिवि सोमो अधिश्रितः सोमेनादित्या बलिनः सोमेन पृथिवी मही अरो नक्षत्राणामेषामुपस्थे सोम आहीनः सोमम् मन्यते परिवाञ्जम् पिंशम् जोषधिम् सोमय्यम् ब्रह्माणो विदुर्नदस्याश्नादिपार्थिवः यत्त्वा सोमप्रतिबन्ति तदाप्यायसे पुनः वायुः सोमस्य रक्षिता समानाम् मासादिः आच्छद्विधानेर्वैः सोमरक्षितः ब्राह्मणामिच्छन्वन्तिष्ठति न ते अश्नादिपार्थिवः चित्तीरावर्गणम् चक्षुराभ्यञ्जनम् द्योर्भूमिः कोश आसीद्यदयात् सूर्यापतिम् रैभ्यासीदहृदयैः योजनी सूर्यायाः भद्रबिन्दासो दाशरैति परिष्कृता स्तोमाः आसन् प्रतिधरः कुरीरम् छन्दवोपदः सूर्यायाः अश्विनाः पराग्निरासीत् पुरोदेवः सोमो वसोजुरभवदश्विनास्ताबुभावरा सूर्यायत्पत्ये संसन्ते मनसा सविता ददात् मनो अस्य आसीद्यौरासीदुदच्छरिः शुक्रावनड्वास्तान्यदयात् सूर्यापतिम् ऋक्सामाभ्यामभिहितौ गावौ ते दामनावैताम् श्रोत्रे ते चक्रे आस्ताम् जैबन्धाश्चराचरः ते चक्रे यात्याव्यानो अक्षाहरः अनोमनस्मयम् सूर्यारोहप्रतीपतिम् सूर्यायाः महतः प्रागात् सवितायमवासृजत् मघासु हन्यन्ते फल्गूनीषु व्यह्यते यदश्विना पृच्छमानावयाः तन्त्रिचक्रेण वहतुम् सूर्यायाः क्वैकम् चक्रम् वामासीत्पदेष्ट्राय तस्थतुः यदयातम् शुभस्पतीयमेयम् सूर्यामुप विश्वे देवानुतद्वामजानन् पुत्रः पितरमवनीतपूषा वेते चक्रे सूर्ये ब्रह्माण तथावीदुः अथैकम् चक्रे यद्गुहा तदद्धातरजिद्वेदुः अय्यमनम् यजामहे सुबन्धुम् प्रतिवेदनम् उर्वारुकमेव बन्धनात् प्रेतो मुञ्चाभिनामुताः प्रेतो मुञ्चाभिनामुतः सुबद्धानामुतस्करम् यथेयमिन्द्रमेभ्यः स्वपुत्रा सुभगासरि प्रत्वाः मुञ्चामि वरुणस्य पाशाद्येन त्वाबध्नात् सविता सुषेवाः। ऋतस्य योनौ सुकृतस्य लोके स्योनम् ते अस्तु सहसम्फलायै। बलस्तेतो नयसहस्तरय्याश्विना त्वा प्रवहताम् रथेन। गृहान् गच्छ गृहपत्नी यथादो वशिनी त्वम् विदधमादासि। इह प्रियम् प्रजायैः ते समृध्यतामस्मिन् गृहे गार्हपत्याय जागृहि। तेनापत्याः तन्वा आम् संस्पृशस्वराजेव्रीजरथमावदासि। इहैवस्तम् मावियोष्टम् विश्वमायुर्व्यश्नुतम्। क्रीडन्तौ पुत्रैर्नत्रेभिर्मोदमानो स्वस्तकौ। पूर्वापरम् च रतौ माययैतौ शिशु क्रीडन्तौ परिजातोर्णवम्। विश्वान्यो भुवना विचष्ट ऋतोऽन्यो विदधज्जायते नवाः। नवो नवो भवति जायमानोऽह्नाम् केतुर्षसाः वेश्यग्रम्। भागम् देवेभ्यो विदधास्यायम् प्रचन्द्रमस्तिरते दीर्घमायुः। परादेहिकामूल्यम् ब्रह्मभ्यो विभजावसु। कृत्यैषा पद्मती भूत्वा जायाविंशते पतिम्। नीललोहितम् भवति कृत्या शक्तिर्व्यज्यते। एधन्ये स्याज्ञातयः पतिर्बन्धेषु बध्यते। अश्लीला तनोर्भवति रुशति पापया मुया। पतिर्यद्बध्वो वाससस्वमङ्गमभ्योन्नुते। आशसनम् विशसनमथो अधिविकर्तनम्। सूर्यायाः पश्य रूपाणि तानि ब्रह्मादसंहरि। दृष्टमेतत्कटूकमे अष्टमद्विषमन्नैतदत्तरे। सूर्यायो ब्रह्मा वेदसयित्माधूयमर्हति। स यत्तत्स्योनं हरति ब्रह्मा वासः सुमङ्गलम्। प्रायश्चित्तेयो अध्येन जाजानरिष्यति। दिवम् भगम् समभारतम् समृद्धवतम् वदन्तामृतोऽध्येषु। ब्रह्माणस्पते पतिमस्यैरोदय चारु सम्फलो वदतु वाचमेताम्। इहेतसाधनपरोगमाथेवम् गावः प्रजयाः वर्धयाथ। शुभैयते श्रेयाः सोमवर्चतो विश्वे देवाः कल्लिहवो मनांसि। इमम् गावः प्रजया संवेशासायम् देवानाम् नवीनातिभागम्। अस्मै नः पूषा मरुतश्च सर्वे अस्मै वो धाता सविता सुवादि। अनिक्षरा रजवः सन्तु पन्थाः नो येभिः सखा योजन्ति नो वरेयम्। सम्भगेन समरीयम् न सन्धाता सृजतु वर्चसा। यच्च वर्चो अक्षेषु सुरायाम् च जाहीरम्। यद्गोष्वश्विना वर्चस्तेने माम् वर्चसावतम्। येन महानज्ञा जघनमश्विनादेन वासुराः। येनाक्षाभ्यञ्चन्तरेणे माम् वर्चसावतम्। यो हरिध्वोदयरप्सा आन्तर्यम् विप्रासरीडरेऽध्वरेषु। अपान्नपान्मधुमती नमोदायाभिन्द्रो वावृधे वीर्यावान्। इदमहं शन्तम् गाभन्तनो दूषिमपोहामि। यो भद्रो रोदनस्तमुदचामि। आस्यैः ब्राह्मणास्तवादेर्हरन्त्वमीरह्निरुदशन् पापाः। अयम् नो अग्निम् पर्येतु पोषन् प्रतीक्षन्ते श्वशूरो देवश्च। छन्ते हिरण्यम् शमु सन्त्वापश्चम् मेतिर्भवतु संयुगस्य तद्वा। छन्दः पश्यतपवित्रा भवन्तु समुपत्या तन्वाम् संस्पृशस्व। खेलसस्य खेलसख्ये युगस्य शतक्रतो। अपानामिन्द्रत्रिष्पूर्वाग्रेणः सूर्यध्वजम्। आशासानासौ मनसं प्रजां सौभाग्यम् नयम्। पत्योरनुव्रता भूत्वा सन्नह्य स्वामृतायकम्। यथा सिन्धुर्नदीनाम् साम्राज्यम् सुषुवे वृषाः। देवात्वम् सम्राज्ञेऽधिवच्चुरस्तम् परेत्य। सम्राज्ञे विश्वशूरेषु सम्राज्ञुतदेवृषु ननान्वः सम्राज्ञे सम्राज्ञुतश्वश्वाः यानन्तन्नवजन्याश्च तत्निरेया देवीरनुदा अभितो ददन्ता तास्त्वा जलसे संव्याजन्तायुष्मदीदम् परीधत्स्ववासाः जीवम् रोदन्ति निरन्तध्वरम् दीर्घ्रामणप्रसीतिम् दीर्घन्नराः वामम् पितृभ्यो जयितम् स मेरिरे मयः पतिभ्यो जनये परिष्वजे शोरम् ध्रुवम् प्रजायैः धारयामि तेष्मानुम् देव्या पृथिव्या उपस्थे तमातिष्ठानुमान्याः सुवर्त्याः दीर्घन्तायुः समितालेणोतु येनाग्निरस्या भूम्या हस्तम् जग्राह दक्षिणम् तेन गृह्णामि ते हस्तम् माव्यशिष्टामयाः सह प्रजयाः च धनेन च देवस्ते सविता हस्तम् गृह्णातु सोमो राजाः सुप्रजम् गृह्णातु अग्निः सुभगाम् जातवेदाः पत्ये पत्नीम् जरदष्टिम् कृणोतु गृह्णामि ते सौभगत्वाय हस्तम् मया पत्याः जरदष्टिर्यथासाः भगो अर्येमा सविता पुरम् धर्मह्यम् तार्हपत्याय देवाः भगस्ते हस्तमङ्गृहीत् सविता हस्तमङ्गृहीत् पत्नी त्वमसि धर्मणाहम् गृहपतिस्तव ममेयमस्तु पोष्यामह्यम् त्वादात् बृहस्पतिः मया पत्या प्रजापति सञ्जीव शरदशतम् दष्टावासोऽव्यदधाच्छुभेकम् बृहस्पतेः प्राशिराः कवीनाम् तेन माम् नारीम् सविता भगश्च सूर्यामिव परिरक्ताम् प्रजयाः इन्द्राग्नीत्या वा पृथिवी मातरिष्वा मित्रावरुणा भगो अश्विनोभा बृहस्पतिर्मरुतो ब्रह्म सोम इमाम् नारीम् प्रजयाः वर्धयन्तु बृहस्पतिः प्रथमः सूर्यायाः शीर्षे केशान् अकल्पयत् तेनेमामश्विना नारीम् पत्ये संशोभयामसि इदम् तद्रूपं यदवस्तयोषाः जायाम् जिज्ञासे मनसा चरन्ति तामन्वद्दिश्ये सखीभिर्नवग्मैः कैमान् बिन्दान् विचर्चत्रपाशान् अहम् विश्यामि मयि रूपमस्या वेदरित्पश्यन्मनसः कुलायम् नस्तेयमन्यमनसोदमुच्चे स्वयम् श्रद्धानो वरुणस्य पाशान् प्रत्वाः मुञ्चामि वरुणस्य पाशाद्येन त्वाबध्नात् सविता सुषेवाः गुरुम् लोकम् सुगमत्रयमन्धाम् कृणोमि तुभ्यम् सह पत्न्यैव उच्यच्छध्वमपरक्षोहनाथेमान् नारीम् सुकृते दधात दातावे पश्चित्पतिमस्ति वेदमगो राजाः पुरयेतु प्रजानन् भगस्तदक्षचतुरः पादाम् भगस्तदक्षचत्वार्युष्पलानि वष्टाः विवेशमध्यतो नमद्धाम् सा नो अस्तु सुमङ्गली सुखम् सुखम् वहतुम् विश्वलोकम् हिरण्यवर्णम् सुवृतम् सुचक्रम् आरोहदोर्ये अमृतस्य लोकम् शौरम् पतिभ्यो वहतुम् क्रीणत्वम् अभ्रातृघ्नीम् वरुणापशिघ्नीम् बृहस्पते इन्द्रापतिघ्नीम् पुत्रिणीमास्मभ्यम् सवितर्वः माहिम् शिष्टम् कुमार्या आम् स्थूणे देवकृते पथि शालाय देव्याद्वारम् शौरम् कृण्वो वधोपथम् ब्रह्मापरम् युज्यताम् ब्रह्मपूर्वम् ब्रह्मान्तरो मध्यतो ब्रह्म सर्वतः अनाव्याधाम् देव पुराम् प्रपद्य शिवास्योनापतिलोके विराज तभ्यमग्रे पर्यवहम् सूर्याम् महतुना सह स नः पतिभ्यो जायान्दाग्नेः प्रजयाः सह पुनः पत्नीमग्निरदायुषा सह वर्चसा दीर्घायुरस्यायः पतिर्जीवादिशरशरम् सोमस्य जाया प्रथमम् गन्धर्वस्ते परः पतिः। द्वितीयो अग्निष्टे बलिस्तुरीयस्ते मनुष्यजाः सोमो ददद्गन्धर्वाय गन्धर्वो दददग्नये वयम् च पुत्रांश्चादादग्निर्मह्यमथो इमाम् आवाहमयम् सुमतिर्वाजिरेवतोऽन्यश्विना हृत्सुकामाः अरंसताम् अभूतम् गोपामिथुनाशोभस्पति प्रियायम् नो दुर्याम् अशीमहि स्वामन्रसानामनसा शिवेन रयिन्धे वीरम् वचस्यम् सुगम् तीर्थम् सुप्रपाणम् शोभस्पति स्थानम् प्रतिष्ठामवदुर्मतिम् हतम् यावोषधयो यानन्यो यानि क्षेत्राणि यावनाः तास्ताः प्रजावतीम् पत्ये रक्षन्तु रक्षसाः एवम् बन्धावरुक्षावसुगम् स्वस्तिवाहनम् यस्मिन् वीरो नरिष्यत्यन्येषाम् विन्दते वसु इदम् सुमेन शृणुतययाशिषा दम्पतीनामश्नुतः एकम् धर्वाप्सरसश्च देवीरेषु वानस्पत्येषु जेधीतस्थः शोरास्ते अस्ये वद्धै भवन्तु माहिंसुर्वहतु मोह्यमानम् ये वद्धश्चन्द्रम् वहतु यक्ष्मायन्ति जनान् अनु पुनस्तान्यज्ञाः देवालयन्तु यथागताः मावीदम् परिपन्थिनो यासीदन्ति दम्पती सुगेन दुर्गमतीः रामपद्धान्तरादयः शङ्काशया व्यवहतुम् ब्रह्मणा गृहैरघोरेण चक्षुषा वित्रियेण पर्याणद्धम् विश्वरोः मय्यदस्ति शोणमतिभ्यः सविता तत्क्रीणोतु शिवानारीरवस्तमागन् लिमम् भाता लोकमस्तीति देश तावैः अश्विनाभा प्रजापतिः प्रजयाः वर्धयन्तु आत्मन्वत्युर्वरानारीयमागम् तस्याम् नरोपपदबीजमस्याम् सर्वः प्रजाम् जनयद्दक्षिणाभ्यो दुर्गवेषभस्य रेताः प्रतीतिष्ठ विरारसि विष्णोरिवेह सरस्वती शिनीवालिप्रजायताम् भगस्य सुमहता वसत् उद्गवोर्मिश्रम्याहन्तापो योक्तानि मुञ्चत मानुष्कृतौ येनाज्ञाशूरमागताम् अघोरचक्षुरपरग्नीस्योनाशग्मासुदेवासुयमाहेभ्यः वीरसोर्देवतामासन्तैषयैवनस्य माना अदे विज्ञवादिग्निहैः शिवामशुभ्यः सुयमा सुवर्चाः प्रजापतेमग्निम् गार्हपत्यम् सफलया उत्तिष्ठे दक्षिमिच्छन्तीतमानाः अहम् ते अभिभोष्वाद्गृहात् शून्यैषेणोत्तिष्ठाराते प्रपतमेहरम् स्थाः यदा गार्हपत्यमसपर्यैर्पूर्वमग्निम् मधुरियम् अथ सरस्वत्यै नारीभ्यश्च नमस्कुरु शर्म कर्मेदमाहास्यै नार्याः उपस्तरे श्रीवायुप्रजायताम् भगस्य सुमहता वसत् यम् बल्बाजम् यस्य चर्म चोपस्तृणीधन तदारोहलु प्रजाया कन्याः विन्दते पतिम् उपस्तृणीः बल्बाजमधिकर्माणि योहीते तत्रो भविष्यतु प्रजानमग्निम् समर्यतु आरोहधर्मोपशीलाग्निमेष देवोऽहन्ति रक्षांसि सर्वाः इह प्रजाञ्जनपत्ये अस्मै सुज्येष्ठोऽहमत्पुत्रस्तरेणः वितिष्ठन्ताम् मातुरस्य उपस्थान्नानारोहा पशवो जायमानाः सुमङ्गलेवसी देवमग्निम् सम्पत्ति प्रतिभूषेह देवान् सुमङ्गले प्रतरणी विधानाम् सुषेवापत्यश्वशूराय शम्भोः शोणाश्वश्वये प्रगृहान् विषेमान् शोणाभवश्वशूरेभ्यः शोणापत्ये गृहेभ्यः शोणास्यै सर्वस्यै विशेष शोणापुष्टायीषाम् भव सुमङ्गलीजम् वधूरिमाम् समेत पश्यत। सौभाग्यमस्यै दत्त्वा दौर्भाग्यैर्विपरेतन जातुर्भार्दो युवतयोजाश्चेहजरतीरपि वर्त्योन्वास्यै सन्दत्तास्त्रम् विपरेतन रुक्मप्रत्तारणम् मह्यम् विश्वारूपाणि बिभ्रतम् आरोहत्सूर्यासावित्रीर्हते सौभागायकम् आरोहकल्पम् सुमनस्य मानेह प्रजाञ्जपत्ये अस्मै इन्द्राणीव सुबुधा मध्यमाना ज्योतिरग्रापुषः प्रतिजागरासि देवाग्रेण्यपद्यन्त पत्नी समस्पृशन्त तन्वस्तनोभिः सूर्येव नारी विश्वलोपावहित्वा प्रजापति पत्या सम्भावेह उत्तिष्ठेतो विश्वावसो नमरेणामहे त्वा यामिमिच्छपितृषदम् व्यक्ताम् सरे भागो जनुषा तस्य विद्धि अप्सरसः सधमादम् वदन्ति हविर्धानमन्तरासूर्यम् च तास्ते चैत्रमभिराः परेहि नमस्ते गन्धर्वतुराः कृणोमि नमो गन्धर्वस्य नमसे नमो भावाय चक्षुषे चर्णः विश्वावतो ब्रह्मणा ते नमोऽभिजायाः सरसः परेहि कायावयम् सुमनसस्यावोदितो गन्धर्वमाभिः वृताम परम् सदेवः परमम् सदस्तमयम् वयत्र प्रतिरन्त आयुः संवेदनावृद्धिरेषु माता पिता च वेदसोभवासः मय्य इव योषामधीरोहैनाम् प्रजाम् गृह्वासामिह पश्यतम् रयम् ताम् कोशम् क्षिवत मामेरय स्वयस्याम् बीजम् मनुष्या यान ऊरोषति विश्वयाः निजस्याः मुसन्तः प्रहरेम सेवाः आरोहोर्वस्वहस्तम् वरिषयस्व जायाम् सोमनस्य मानः प्रजाम् गृह्वासामिह मोदमानो दीर्घम् वामानुस्रभितारेणो आवाहम् प्रजाम् जनयत प्रजापतिरहोरात्राभ्याम् समानत्वर्यमा अदुर्मङ्गले परिलोकमाविषेमम् शन्नो भवद्दिपदे सञ्चतुष्पदे देवैर्दत्तम् मनोना साकमेतद्बाधूयम् वासो बद्धश्च वष्टम् यो ब्रह्मणे जिगतुरेदरादिसयद्रक्षाम् शतल्पालिहन्ति यम् मे दत्तो ब्रह्मभागम् बाधूयोर्बाधूयम् वासो बद्धश्च वस्त्रम् युवम् ब्रह्मणे नमन्यमानौ बृहस्पते साकमिन्द्रश्च दत्तम् शोराज्योरेरधिमुध्यमानो हसामुदौहः सामोदरमानौ सुगोसु पुत्रौ गृहौ च राधो जीवा उषतः विभातीः नवम् वसानस्वरभिः सुवासाः उदागाम् जीवानुषतः विभातीः आण्डात्मदत्रीयाः मुक्षीश्वरमादेन सस्परि शुम्भरीत्यावाः पृथिवी अन्तीगुम् नेमहिव्रते आवः सप्तसुस्रवम् देवी स्थानोः मुञ्चन्तम् भरः सूर्यायैः देवेभ्यो मित्राय वरुणाय च ये भूतस्य प्रजयस्तेभ्य इदमाकरम् नमः यदेभिषः पुरा यत्त्वभ्य आदृताः सन्धाता सन्ध्यम् मघवाः पुरोवसुम् निष्कर्ता विक्रोतम् पुनः अपास्मत्तम उच्छतुरीलम् विषङ्गमुतलोहितम् यत् निर्दहनीयावृषातख्या आस्मिन् ताम् स्थानावध्यासजामि यावते कृत्या उपवासने यावन्तो राज्ञो वरुणस्य पाशाः व्यद्धयो या असवृद्धयो या अस्मिन् ताः स्थानावधि साधयामि या मे प्रियतमातमोः सा मे विभाय वाससः तस्याग्रे त्वम् वनस्पते देवीम् कृष्णमा वयम् रीषाम ये अन्तायामतीस्तु च योतवो ये च तन्तवः वासो यत्पत्नीभिर्तम् तन्नस्यो नमुपस्पृशात् उषतीः कन्यलाः इमाः पितृलोकात्परीयतीः अवदीक्षामसृक्षत स्वाहा। बृहस्पतिनावसृष्टाम् विश्वे देवा अधारयन् वर्चो गोषु प्रविष्टम् यत्तेनेमाम् संसृजामसि बृहस्पतिनावसृष्टाम् विश्वे देवा अधारयन् तेजो गोषु प्रविष्टम् यत्तेनेमाम् संसृजामसि बृहस्पतिनावसृष्टाम् विश्वे देवा अधारयन् भगो गोषु प्रविष्टो यस्तेनेमाम् संसृजामसि बृहस्पतिनावसृष्टाम् विश्वे देवा अधारयन् यशो गोषु प्रविष्टम् यत्तेनेमाम् संसृजामसि बृहस्पतिनावसृष्टाम् विश्वे देवा अधारयन् वयो गोषु प्रविष्टो यस्तेनेमाम् संसृजामसि बृहस्पतिनावसृष्टाम् विश्वे देवा अधारयन् रसो गोषु प्रविष्टो यस्तेनेमाम् संसृजामसि यदि मे केशिनो जनाः गृहे समनर्तिषु रोदेन कृण्वन्तोघम् अग्निष्टा तस्मादेन सस्वमिताद प्रमुञ्चताम् यदि यन्दुहिता शरोदगृहे रोदेन कृण्वत्याहम् अग्निष्टा तस्मादेन सस्वमिताद प्रमुञ्चताम् यज्जामयो यद्यौपतयो गृहे समनर्तिषु रोदेन कृण्वतीरघम् अग्निष्टा तस्मादेन सस्वमिताद प्रमुञ्चताम् यत्ते प्रजायाम् पशुर्यद्वा गृहेषु निष्ठीतमघगद्भिरघम् गतम् अग्निष्टा तस्मादेन सस्वमिताद प्रमुञ्चताम् इयन्नार्युपब्रूहे पौराण्यावपन्थिका दीर्घायुरस्तु मे पतिर्जीवादिशरशरम् इहेमाविन्दसन्नोदचक्रवाकेव दम्पती प्रजैनो स्वस्तयो विश्वमायुर्व्यच्युताम् यदा सन्ध्यामोपधाने यद्वा पवासने कृतम् विवाहे कृत्याय्याम् चक्रुरास्नाने ताम् निरध्वसि यद्दुष्कृतम् यच्छमालम् विवाहे वाहतौ च यत् तत्सम्भरस्य सम्फले विद्महे दुरितम् भयम् सम्फले मलम् सादयित्वा सम्फले दुरितम् भयम् अहोमयज्ञयाः शुद्धाः प्रणायोम् निरायः कृत्रिमः कङ्कदर्शनरण्येषः अपास्याह्येश्चम्मलमलधीरण्यम् लिखात् अङ्गादङ्गाद्वयमस्यापयक्ष्मम् निदध्वति तन्मा प्रापत्पृथिवीम् मोददेवाम् दिवम् मा प्रापदुर्वा आन्तरिक्षम् अपो मा प्रापन्मलमेतदग्ने यमम् मा प्रापत्पृथिवीम् च सर्वान् सन्तानह्या विपयदा पृथिव्याः सन्तानह्या विपयसौरधीनाम् सन्तानह्या विप्रजयाधनेन सालन्वद्धासमहीवाजमेमम् अमोहमस्मितात्त्वसामाहमस्मिर्गम्यहम् पृथिवी त्वम् ताविह सम्भावाम प्रजामाजनयामहै जयन्ति नावग्रहः पुत्रियन्ति सुदानवः अरिष्टासूदरे वै बृहते वाजसादरे ये पितरो वधूदर्शा इमम् महतुमागमन् ते अस्यै मध्ये सम्पत्नी प्रजावच्छर्म यच्छन्तु एदम् पूर्वागम् दशनायमाना प्रजामस्यै द्रवीणम् चेह दत्त्वा ताम् वहन्त्वगतस्यानुपन्थाम् विराडिदम् सुप्रजाच्यजैषीत् प्रबुध्यस्व सुबुधा बुध्यमाना दीर्घायुत्वाय शरदाय गृहान् गच्छ गृहपत्नी यथा दीर्घम् तायुः सवितारेवासु। इति चतुर्दशं काण्डम् समाप्तम्।